दशमस्कन्धः अथाष्टपञ्चाशत्तमोऽध्यायः 58th chapter. श्रीशुक उवाच एकदा पाण्डवान् द्रष्टुं प्रतीतान् पुरुषोत्तमः इन्द्रप्रस्थं गतः श्रीमान् युयुधानादिभिर्वृतः दृष्ट्वा तमागतं पार्थ मुकुन्दमखिलेश्वरम् उत्तस्तुः युगपद्वीराः प्राणामुख्यमिव आगतं परिष्वज्याच्युतं वीरा अङ्गसङ्गहतेन सह सानुरागस्मितं वक्त्रं वीक्ष्य तस्य मुदं ययुः युधिष्ठिरस्य भीमस्य कृत्वा पादाभिवन्दनं पाल्गुणं परिरभ्यात् यमाभ्यां च अभिवन्दितः परमासनम् आसीनं कृष्णाकृष्णमनिन्दिता नवोढा व्रीडिता किञ्चित् शनैरेत्याभ्यवन्दत तथैव सात्यकिः पार्थैः पूजितश्चाभिवन्दितः निशसादासनिन्ये च पूजिता पर्युपासत पृथां समागत्य कृताभिवादनः तयातिहार्दाद्रदृशाभिरम्भितः आपृष्टवान् तान् कुशलं सहस्रुषां पितृष्वसारं परिपृष्टबान्धवः तमाह प्रेमवैक्लव्य रुद्धकण्ठाश्रुलोचना स्मरन्ती तान् बहून् क्लेशान् क्लेशापायात्मदर्शनम् तदैव कुशलं नोऽभूत् सनाथास्ते कृता वयं ज्ञातिनः स्मरता कृष्ण भ्राता मे प्रेषितस्त्वया न तेऽस्ति स्वपरभ्रान्तिः विश्वस्य सुहृदात्मनः तथापि स्मरतां शश्वत् क्लेशान् हंसि हृदि स्थितः युधिष्ठिर उवाच किं न आचरितं श्रेयः न वेदाहमधीश्वर योगेश्वराणां दुर्दर्शो यन्नो दृष्टः कुमेधसा इति वै वार्षिकान् मासान् राज्ञा सोऽभ्यर्थितः सुखं जनयन्नयनानन्दम् इन्द्रः प्रस्थौकसां विभुः एकदा रथमारुह्य विजयो वानरध्वजं गाण्डीवं धनुरादाय तूणो च अक्षयसायकौ साकं कृष्णेन सन्नद्धो विहर्तुं विपिनं वनं बहुव्यालमृगाकीर्णं प्राविशत् परवीरः तत्राविद्यच्चरैर्व्याघ्रान् सूकरान् महिषान् रुरोन् शरभान् गवयान् खड्गान् हरिणान् शशशल्लकान् तानिन्युः किङ्कराराज्ञे मेध्यान् पर्वण्युपागते त्रिट्परीतः परिश्रान्तो बीभत्स्युः यमुनामगात् तत्रोपस्पृश्य विशदं पीत्वा वारिमहारथो कृष्णो ददृशतु कन्यां चरन्तीं चारुदर्शनां तामासाद्य वरारोहां सुद्विजां रुचिराननां पप्रच्छः प्रेषितः सख्या फाल्गुनः प्रमदोत्तमां का त्वं कस्यासि शुश्रोणि कुतोऽसि किं चिकीर्षसि मन्ये त्वां पतिमिच्छन्तीं सर्वं कथय शोभने कालिन्द्युवाच अहं देवस्य सवितुः दुहिता पतिमिच्छति विष्णुं वरेण्यं वरदं तपः परममास्तिथा नान्यं पतिं वृणे वीर तमृते श्रीनिकेतनं तुष्यता मे स भगवान् मुकुन्दः नाथ संशयः कालिन्दीति समाख्याता वसामि यमुना जले निर्मिते भवने पित्रा यावत् अच्युतदर्शनं ततावदत्कुडाकेशो
वासुदेवाय सोपिता रथमारोप्य तद्विद्वान् धर्मराजमुपागमत् यदैव कृष्टः सन्दिष्टः पार्थाना परमाद्भुतं कारयामास नगरं विचित्रं विश्वकर्मणा भगवान् तत्र निवसन् स्वानां प्रियचिकीर्षया अग्नये खण्डवं दातुम् अर्जुनस्यास सारथिः सोऽग्निस्तुष्टोदनुरधात् हयान् श्वेतान् रतं नृप अर्जुनायाक्षणौ तूर्णौ वर्म चाभेदमस्त्रिभिः मयश्च मोचितो वह्नेः सभां सख्य उपाहरत् यस्मिन् दुर्योधनस्यासीत् जलस्थलदृशी प्रमः स तेन समनुज्ञातः सुहृद्भिश्चानुमोदितः आययौ द्वारकां भूयः सात्यकि प्रमुखैर्वृतः अथोपयेमे कालिन्दीं सुपुण्यऋत्वृक्ष ऊर्जिते वितन्वन् परमानन्दं स्वाना परममङ्गलम् विन्दानुविन्दौ आवन्त्यौ दुर्योधनवशानुगौ स्वयंवरे स्वभगिनीं कृष्णे सक्तां न्यषेधतां राजादिदेव्यास्तनयां मित्रविन्दां पितृष्वसुः प्रसह्य हृतवान् कृष्णो राजन् राज्ञां प्रपश्यतां नग्नजित् नाम कौसल्य आसीत् राजाधिधार्मिकः तस्य सत्याभवत्कन्या देवी नाग्नजिती नृप न तां शेकुलनृपावोढुम् अजित्वा सप्तगोवृषान् तीक्ष्णशृङ्गान् सुदुर्दर्शान् वीरगन्धासहान् खलान् तां श्रुत्वा वृषजिल्लभ्यां भगवान् सात्वतां पतिः जगाम कौसल्यपुरं सैन्येन महतावृतः स कोसलपतिः प्रीतः प्रत्युत्थानासनादिभिः अर्हणेन अपि गुरुणा पूजयन् प्रतिनन्दितः वरं विलोक्याभिमतं समागतं नरेन्द्रकन्या चकमे रमापतिं भूयादयं मे पतिराशिषो मलाः करोतु सत्याय मे धृतो व्रतैः यत्पादपङ्कजरजः शिरसा बिभर्ति श्रीः अब्जजः स गिरिशः सह लोकपालैः लीलातनु स्वकृतसेतुपरीप्स एषः काले ददत्स भगवान् मम केन तुष्येत् अर्चितं पुनरित्याह नारायण जगत्पते आत्मानन्देन पूर्णस्य करवाणि किमल्पकः श्रीशुक उवाच तमाह भगवान् हृष्टः कृतासनपरिग्रहः मेघगम्भीरया वाचा सस्मितं कुरु नन्दन श्रीभगवानुवाच नरेन्द्रयाज्ञा कविभिर्विगर्हिता राजन्यबन्धोः निजधर्मवर्तिनः तथापि याचे तव सौहृदेच्छया कन्यां त्वदीयां न हि शुल्कदा वयम् राजोवाच कोऽन्यस्तेऽभ्यधिको नाथ कन्यावरैहेप्सितः गुणैकधाम्नो यस्याङ्गे श्रीर्वसति अनपायिनी किं तु अस्माभिः कृतः पूर्वं समयः सात्वतर्षभ पुंसां वीर्यपरीक्षार्थं कन्यावरपरीप्सया सप्तैते गोवृषा वीर दुर्दान्ता दुरवग्रहाः एतैर्भग्नासु बहवो भिन्नगात्रा नृपात्मजाः यदि मे निगृहीता स्युः त्वयैव यदुनन्दन वरो भवान् अभिमतो दुहितुर्मे श्रियः पते एवं समयमाकर्ण्य
बद्ध्वा परिकरं प्रभुः आत्मानं सप्तधा कृत्वा न्यगृह्णात् लीलयैव तान् बद्ध्वा तान् दामभिः शौरिः भग्नदर्पान् हतौजसः व्यकर्षल्लीलया बद्धान् बालो दारुमयान्यथा ततः प्रीतः सुतां राजा ददौ कृष्णाय विस्मितः तां प्रत्यगृह्णात् भगवान् विधिवत्सदृशीं प्रभुः राजपत्न्यश्च दुहितुः कृष्णं लब्ध्वा प्रियं पतिं लेभिरे परमानन्दं जातश्च परमोत्सवः शङ्खभैर्यानकानेदुः गीतवाद्यद्विजाशिषः नरा नार्यः प्रमुदिताः सुवासस्रगलङ्कृताः दशधेनुसहस्राणि पारिबर्हमदाद्विभुः युवतीनां 300 निष्कग्रीवसुवाससा नवनागसहस्राणि नागाच्छतगुणान् रथाच्छतगुणान् अश्वान् शतगुणान् नरान् दम्पतीरथमारोप्य महत्या सेनया वृतो स्नेहप्लकिन्न हृदयः यापयामास कोसलः श्रुत्वैतद्रुरुधुर्भूपा नयन्तं पतिकन्यकां भग्नवीर्या सुदुर्मर्षा यदुभिर्गोवृषैः पुरा तानस्य तशरव्रातान् बन्धुप्रियकृदर्जुनः गाण्डीवी कालयामास सिंहक्षुद्रमृगानिव पारिबर्गमुपागृह्य द्वारकामेत्य सत्यया रेमे यदूनां वृषभः भगवान् देवकीसुतः श्रुतकीर्ते सुता भद्रा उपयेमे पितृष्वसुः कैकेयी भ्रातृभिर्दत्तां कृष्णः सन्तर्दनादिभिः सुतां च मध्राधिपतेः लक्ष्मणां लक्षणैर्युतां स्वयंवरे जहारैकः स सुपर्णः सुधामिव अन्याश्चैवं द्विधा भार्याः कृष्णस्यासन् सहस्रशः भौमं हत्वा तन्निरोधात् आहृताश्चारुदर्शनाः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे अष्टमहिषी उद्वाहो नाम 85तमोऽध्यायः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।